ॐ हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजा निगर्भधमा त्वमजासि गर्भधम् गायतरी त्रिष्टुप् च गत्यानुष्टुपङ्क्त्या सह बृहतिषणिहा काकुकसूचिभिः संयन्ददवा द्विपादा चाश्चातुकपादा स्त्रीपादा चाश्च खटपादाः विछन्दा चाश्च सछन्दाः सूचिभिः संयन्ददवा साहस्तोमाः साह छन्दस आवृताः साह प्रमारिखायाः सप्तदेव्याः पूर्वेखां पन्था मनोदृश्यधीरा अन्वालेभिरे रथ्यो नारसमीन्ना जज्जाग्रतो दूरमुदयति दैवन्तदोषवतश्च तथैवैति दूरङ्गमञ्ज्योतिखाञ्ज्योतिरे कन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मनीखिनो यज्ञे कृण्वन्ति विदधे क्षुधीराः यदा पूर्वं जक्षामन्ताः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु तत्प्रज्ञानमुत चेतो धृतिश्चज्योतिरन्तरामृतं प्रजासु दशमानरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भाविषयत् परिगृहीतममृतेन सर्वं जेन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु दशमिन् ऋचः सामजज्जो गुंखे दशमिन् न प्रतिष्ठिता रथना भाविवाराः दशमिंश्चेतागुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथेरसवा निवज्जन्मानुक्षान्ने नीयते भीषुभिर्वाजिन एव हृत्प्रतिष्ठन् जादाधीरञ्जाविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ